श्रीमते सच्चिदानन्दमूर्तये परमात्मने सत्याय शिवरूपाय सुन्दराय च मङ्गलं विश्वातर्वर्तिगोलानां विभ्रमभ्रमहेतवे आर्तार्तिहरणद्योग सङ्गराय च मङ्गलम् ओ गायत्रीमातृहृत्पद्मकोशपीठाधिवासिने अनीश्वराय नाथाय सत्यकामाय मङ्गलम् रुक्सामयाजुषाथर्वा प्रणवप्रभवाय च पञ्चभूतात्मने पञ्च शिल्पकर्त्रे च मङ्गलम् ओ मन्वादीनां महरीणाम् पञ्चानां जनकायते न्तकोटिविश्वानां सवित्रे शुभमङ्गलम् सहस्राक्षाय देवाय सहस्रशिरसे सते सहस्रपादपद्माय शाश्वताय च मङ्गलम् लोकपालानां शास्त्रे भक्तिमहाक्षये कवये ब्रह्मणे विश्वकर्मणे शुभमङ्गलम् किरीटिने कुण्डलिने मुक्ताग्रैवेयकाय च हैमयज्ञोपवीताय प्रभवे शुभमङ्गलम् ओ सुरकिरीताग्रा पद्मरागारुणाघ्रये श्रुतिमात्रध्वस्तपापौघ नामे च शुभमङ्गलम् अणवे महतः सर्वे गुरुवे लघुवे च ते ईशाय वशिने प्राप्त कामाय जय सर्वदैवतरूपाय सर्वागमफलाय च सर्वयज्ञात्मने सर्वसाक्षिणे शुभमङ्गलम् सङ्कर्मणे संकृतये स्थापत्यामृतवर्षिणे श्रीमद्विराट् विश्वकर्म ब्रह्मणे ओ सच्चिदानन्दमूर्तये परमात्मने सत्याय शिवरूपाय सुन्दराय च मङ्गलम् ॐ विश्वकर्मणे नमः ॐ श्रीविश्वकर्मणे नमः ओ कर्मणे नमः